चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजा आनन पद्मार्गं गजाननमगर्निशम् अनेकदन्तं भक्तानां एकदन्तम् उपास्महे एकदन्तं महाकायं तत्स्वकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देहं गणनायकं भूतगणादिसेवितं कवितजम्बो फलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम् ॐ गुरुब्रह्मा गुरुविष्णुः गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ॐ सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धोर्भवतो महेश्वरः पद्मभद्रा विशालाक्षि पद्मं केशरवर्णमि नित्यं पद्मालया देवी श्यामं पातु सरस्वती भगवती भारती नाकु विद्या बुद्धि चदुवु संध्य पाडि पंट अन्नमु वस्त्रमु శ్రేయస్సు కళాకాంతి అన్నిటినిచ్చి చల్లంగా దీవించవమ్మ శ్రీ భగవతి సరస్వతమ్మ। ఓం భూర్భువస్సః తస్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న